श्रीदेहळीशसुप्रभातम्। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूला कर्तव्यं दैवमाह्निकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज। उत्तिष्ठ कमलाकान्ता त्रैलोक्यं मङ्गलं कुरु। सम्पन्नगोपनगरेश्वरि लोकनाथे वक्षो विहाररसिके बलिमर्दनस्य। कारुण्यरूपिणि समाश्रितकल्पवल्ली पुष्पालयेस्तु वरदे तव सुप्रभातम्। प्रह्लादतार्क्ष्यबलिशुक्रनमुच्यनन्त लक्ष्मीमृकण्डुमुनिवासुकिसेव्यमानम्। कासारभूतमहदाह्वय दिव्यसूरि सम्मर्दनोत्सुकमहं शरणं प्रपद्ये। श्रीपञ्चकृष्णविपिनस्थलनित्यवास श्रीभूमिनायकमहाबलिभञ्जनोत्क विक्रान्तविश्वपुरुहूतपदप्रदायिन् जिष्णो त्रिविक्रमहरे तव सुप्रभातम्। भक्त्या द्विसप्ततिचतुर्मुखपूजिताङ्घ्रे निःसीमवैभवजगत्त्रयसर्वबन्धो पुष्पालया हृदयपद्मलसद्विरेफ स्वामिंस्त्रिविक्रमहरे तव सुप्रभातम्। प्रज्ञावतां परिबृढः पुरतो मृकण्डुः त्वां सर्वभूतसुहृदं तपसा प्रसन्नम्। ईट्टे वचो हृदयदूरगमीढ्यरूपं देवस्तव प्रियहरे तव सुप्रभातम्। अम्भोदे सुचिरं प्रवर्षति नभो देशेऽन्धकारावृते शीतार्ते क्षणदान्तरे निवसनालाभात् क्वचिद्देहळीम्। लब्ध्वा गोपपुरे मुनित्रितयमप्यन्योन्यसम्मर्दितम् साक्षात् त्वामकरोः ततः खलु भवान् श्रीदेहळीशोऽभवत्। ज्योतिर्मयान्यतुलविक्रमशक्तियुक्तानि आशाविसारिजयनादमुदीरयन्ति। पञ्चायुधानि निगमान्तगणाभिमृग्य श्रीदेहळीश भगवंस्तव सुप्रभातम्। श्रीमान् कृताञ्जलिरसौ परकालसूरिः त्वद्भक्तितुन्दिनुर्गमान्तसाराः गाथागदन् अनुपमा मधुनिर्विशेषाः स्तौति त्रिविक्रमहरे तव सुप्रभातम्। आद्यास्त्रयो मुनिवराः शठवैरिसूरिः श्रीभट्टनाथकुलशेखरभक्तिसाराः गायन्ति ते चरणविक्रमणापदानम्। श्रीमन्त्रिविक्रमहरे तव सुप्रभातम्। भास्वानुदेति विशदीकुरुते मयूखान् मन्दं विकासयति पद्मवनानि मह्याम्। नीडोत्थिता मुखरयन्ति दिशो विहङ्गाः स्यात्सुप्रभातमतुलं तव देहळीश। पण्णाधुनी सलिलपूर्णसुवर्णकुम्भ भ्राजिष्णुमस्तकतटोद्विरदः पुरस्तात् ठत्यलङ्कृततनुः सह वाद्यघोषैः देहळ्यधीश भगवंस्तव सुपतम्। आराधनाय तुलसी सलिलप्रसून गन्धाम्बराभरणदर्पणधूपदीपाः सङ्गत्य सन्निधिगताः परिचारकास्ते स्वाराध्यदेव भगवंस्तव सुप्रभातम्। स्नाता विशुद्धवसना भवदीय नित्य नैमित्तिकोत्सवनिरीक्षणबद्धतृष्णाः आयान्ति वैष्णवजनाः कलितोर्ध्वपुण्ड्राः भो देहळीश भगवंस्तव सुप्रभातम्। शच्या वृषा तव शिशे विषयोपयातः स्तम्भे रमं समधिरुह्य फलोपहारः पूतां निवेश्य पुरतः सुरभिं सवत्साम् सर्वज्ञगोपपुरनायकसुप्रभातम्। द्वारे पुरान्तकधनाधिपधर्मराज क्रव्यादपाशिपवमानहविर्भुगाद्याः दिङ्नायकास्तव निदेशकरा उपेताः देवादिदेव भगवंस्तव सुप्रभातम्। पूर्वानिलः प्रसरति त्रिगुणोपपन्नः गाढं स्पृशन् वकुलचन्दनमल्लिकादीन् विद्याधराश्च सह तुम्बुरुनारदाद्यैः गायन्ति गानरसलोलुपसुप्रभातम्। भक्ताङ्घ्रिरेणुरचिताः प्रतिबोधसूक्तीः। गोदाकृता मधुजरीरिव सूक्तिमालाः। गायन्ति वैष्णवजनाश्रुतिमौलिसाराः श्रुत्यग्रवेद्य भगवंस्तव सुप्रभातम्। श्रीनाथयामुनयतीश्वरकूरनाथ लोकार्यसौम्यवरयोगिमुखा महान्तः। शंसन्ति देशिकवरास्तव मङ्गलानि श्रीवल्लभादिमगुरो तव सुप्रभातम्। गोपालका उषसि कण्ठनिबद्धघण्टाः वत्सोत्सुकासृतपयोदरभारनम्राः। धेनून् दुहन्ति यदुनाथ गृहेषु दुग्धम् दुग्धप्रियव्रजकुलाधिपसुप्रभातम्। आदिष्टा हरिणा जनिव्रजकुले या योगमाया पुरा गुप्तं तन्निलयं जगादकुपितात् कंसान्नृशंसाद्भिया। दुर्गा साष्टभुजा सती त्रिजगतां संरक्षकं हन्तसा रक्ष्या रक्षति तां व्यथां निरसितुं लब्धास्पदात्रालये। आशासिताशु कविना कलिमर्दनेन कात्यायनी प्रियपरा जगदेकवीरं त्वां पात्यधृष्यमनिगं धृतदेहिकाहो भक्त्येकलभ्य भगवंस्तव सुप्रभातम्। मालोलगोपपुरनायकसूरिसेव्य श्रीदेहळीशदितिजामरवन्दिताङ्घ्रे। उत्तिष्ठ शेषशयनादरविन्दनेत्र भक्तान् समीक्ष्य परितोषय सुप्रसन्नः। जय जय निसर्गबन्धो जय जय पुष्पापते दयासिन्धो जय जय जगत्त्रयेन्दो जय जय देहळ्यधीश गोविन्द। श्रीमद्गोपपुरेश्वरस्य करुणा वाराम्निदेहळीनाथस्यामृतनिर्विशेषमनघं श्रीसुप्रभातस्तवं श्रीवासेन वधूलवंशजनुषा क्लृप्तं पठन्ति हये ते विन्दन्ति सुदीर्घमायुरचलां लक्ष्मीं विधूतामयाः। इति श्रीदेहळीशसुप्रभातं सम्पूर्णम्।